मे सरस्वती च महेन्द्रश्च मे विष्णु महेन्द्रश्च मे बृहस्पतिश्च महेन्द्रश्च मे मित्रश्च महेन्द्रश्च मे वरुणश्च महेन्द्रश्च मे बुधः च महेन्द्रश्च मे धाता च महेन्द्रश्च मे विष्णुश्च महेन्द्रश्च मे विष्णुः च महेन्द्रश्च मे मरुतश्च महेन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च महेन्द्रश्च मे अन्तरिक्षं च महेन्द्रश्च मे
वर्णं तमसः परस्यात् तमेवं विद्वानमृतः भवति नान्यपन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तत्शरीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचा
क्षेत्राणां पतये नमो नमो कृताय अन्त्याय वनानां पतये नमो नमो रोहिताय सपतये वृक्षाणां पतये नमो नमो कक्षाणां पतये नमो नमो भुवन्तये औषधीनां पतये नमो नमो उच्चैर्घोषाय क्रन्दयते पतीनां पतये नमो नमो दिव्यादिनां व्याधिनीनां पतये नमो नमो कक्राम्यशृङ्गिने सेनानां पतये नमो नमो निचेरणे पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो शयानेभ्यश्च वो नमो नमो
Thank you.